पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासि दाज्यं ग्रीष्म इद्मा शरद्धवि तं यज्ञं भरिष्यि प्रोक्षण पुरुषं जातं व्रता तेन देवा अजयन्त साध्या ऋषियच्छे तस्मात् ज्ञात सर्वभूता सम्भूतं कुशलाजं पशुन्तात् चक्रे वायव्या नारण्यान् प्राज्ञाश्चे तस्मात् ज्ञात सर्वभूता ऊचा सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् जज्जुस्तस्मात् जायत जज्जुस्तस्मात् जायत छन्दांसि जज्ञिरे तस्मात् जज्जुस्तस्मात् जायत छन्दांसि जज्ञिरे तस्मात् जज्जुस्तस्मात् जायत तस्मादश्वा अजयान्त येके चोभया दता गावोः जज्ञिरे तस्मात् तस्मात् जाता अजावया यत्पुरुषं व्यदधु कतिदा प्रकल्पयन् मुखं किमस्य को बाहु काहुरुपादा उच्यते ब्राह्मणस्य मुखमासीद बाहुराजान्यकृतः पद्भ्या शूद्र अजायत चन्द्रमा मनसो जातश्चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च